सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। 40तमः श्लोकः। तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। पदच्छेदः। तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। अन्वयः। हे भगवति, तव मणिपूरैकशरणं तिमिरपरिपन्थिस्फुरणया शक्त्या तटित्वन्तं स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं श्यामं हरिमिहिरतप्तं त्रिभुवनं वर्षन्तं कमपि मेघं निषेवे। सौन्दर्यलहरी क्रमानुसारं स्वाधिष्ठानचक्रस्य अधः मणिपूरचक्रमस्ति। तस्मिन् स्थिते मेघेश्वर सौदामिन्याम्बाख्ये देवते स्तौति। तव मणिपूरैकशरणं मेघम् अहं निषेवे। तं मेघं शक्त्या सह निषेवे। पश्यामः। हे भगवति, तव भवत्याः मणिपूरैकशरणं मेघं। मणिपूरमेव एकं शरणं गृहम् आश्रयं यस्य तं षड्दलमणिपूरचक्रमध्ये निलयम्। मणिपूरस्थाने जलतत्त्वमिति अस्माभिः ज्ञातम्। मणिपूरचक्रस्थितं मेघं वा मेघेश्वरं शिवं तिमिरपरिपन्थिस्फुरणया शक्त्या तिमिरस्य मणिपूरगतस्य तिमिरस्य मणिपूरचक्रं तामिस्रलोकः इति प्रसिद्धः। तस्य तिमिरस्य परिपन्थि विरोधि स्फुरणं कान्तिः यस्याः सा तया शक्त्या। परिपन्थि नाम प्रतिबन्धकं नाशकं, स्फुरणं स्फूर्तिः कान्तिः प्रकाशः। मणिपूरचक्रस्थितस्य तमसः निरासकं स्फुरणं स्थिरप्रकाशः यस्याः तया शक्त्या। तटितरूपया शक्त्या सौदामिन्याख्यया देव्या सौदामिन्यम्बया सहितं तटित्वन्तं मेघं। तटित् सौदामिनी, तडित् इत्यपि उच्यते। सा अस्य अस्ति इति तटित्वान्, तं तटित्वन्तं विद्युद्युक्तं मेघं। पुनः स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम्। स्फुरन्ति च तानि नानाविधानि रत्नानि तैः निर्मितानि आभरणानि भूषणानि तैः परिणद्धं निर्मितं धृतम् इन्द्रधनुः इन्द्रचापः यस्य तं स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम्। पुनः श्यामं मेघं, श्यामवर्णं कृष्णवर्णं, तेन सजलत्वं सूचयति। हरमिहिरतप्तं त्रिभुवनं वर्षन्तं मेघं। हरमिहिरतप्तं, हरः एव मिहिरः सूर्यः। संवर्ताग्निः इति संहाररुद्रः, तेन
तप्तं प्रलयकाले दग्धं हररूपेण मिहिरेण कल्पान्तसूर्येण तप्तं त्रिभुवनं त्रैलोक्यं जगत्त्रयं त्रिभुवनं वर्षन्तं वृष्टिं कुर्वन्तम् अमृतेन सिञ्चन्तं कमपि मेघम् यत्तया निर्देष्टुमशक्यम् अनिर्वचनीयं मेघं मेघात्मना अवस्थितं पशुपतिं मेघेश्वरं शिवम् अहं निषेवे नितरां सेवे भजामि नमामि अतिशयेन भजे अनेन ध्यानेन साधकस्य अन्तःकरणमपि शीतीभवति इति भावः तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।